ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿ ಓಂ. ಏಷಾ ತೇ ವಿಹಿತಾ ಸಾಂಖ್ಯೆ ಬುದ್ಧಿರ್ಯೋಗೇ ತ್ವಿಮಾಂ ಶೃಣು ಬುದ್ಧ್ಯಾ ಯುಕ್ತೋ ಯಯಾ ಪಾರ್ಥ ಕರ್ಮಬಂಧಂ ಪ್ರಹಾಸ್ಯಸಿ ಇತ್ಯಾರಭ್ಯ ತತ್ರ ವಿಸ್ತರೇಣ ಭಗವತಾ ಕರ್ಮಯೋಗಸ್ಯ ಅವಶ್ಯಕತಾ ಪ್ರದರ್ಶಿತಾ ಅಸ್ತಿ. ತೃತೀಯಾಧ್ಯಾಯೇಪಿ ಸ ಏವ ವಿಸ್ತರೇಣ ಉಚ್ಯತೆ ಇತಿ ಸಂಗತಿ. ಜ್ಞಾನಂ ಯೋಗಶ್ಚೋಕ್ತೌ ತತ್ರ ಕರ್ಮಯೋಗಃ ಪ್ರಪಂಚ್ಯತೆ ತೃತೀಯೇನ ಇತಿ ಆಚಾರ್ಯವಚನಂ. ತತ್ರ ಏವಮಸ್ತಿ. ದ್ವಿತೀಯಾಧ್ಯಾಯೇ ಕೇಚನ ವಿಷಯಾಃ ಅವಶಿಷ್ಟಾಃ ಸಂತಿ, ತಾನ್ ಸ್ಪೃष्ट्वा ಅಗ್ರೆ ತೃತೀಯಾಧ್ಯಾಯಂ ಪ್ರವಿಶಾಮಿ. ತತ್ರ ಸಕಾಮಕರ್ಮಕರಣಂ ಅತ್ಯಂತಂ ಭಗವತಾ ನಿಷಿಧ್ಯತೆ. ಸ್ವರ್ಗಾದಿ ಕಾಮನಯ ಯಾಗಾದ್ಯನುಷ್ಠಾನಂ ಯುದ್ಧಾನುಷ್ಠಾನಂ ವಾ ಅತ್ಯಂತಂ ಭಗವತಾ ನಿಷಿಧ್ಯತೆ. ಏವಮುಕ್ತೆ ವೇದವಾಕ್ಯ ವಿರೋಧ ಏವ ಪ್ರತಿಭಾತಿ. ಯತಃ ವೇದೆ ಸ್ವರ್ಗಕಾಮೋ ಯಜೇತ. ಯಾಗಕರಣಂ ಪ್ರತಿ ಸ್ವರ್ಗಕಾಮಃ ಅಧಿಕಾರಿ ವಿಶೇಷಣಂ ಇತಿ ಭಾಸತೆ. यदि स्वर्गकाम एव न स्यात्, स्वर्गकामना एव न स्यात्, तर्हि सः यागं कर्तुम् अनधिकारी भवति इति प्रश्नः भवति. तदर्थं तत्र विस्तरेण भगवता प्रतिपादितमस्ति. तत्र वेदे केवलं प्रवृत्त्यर्थं तादृशः फलविशेषः उक्तः स्यात् नाम, परन्तु तादृशफलं विहायापि फलसामान्यं विहाय इति नोच्यते. यतः फलाभावे प्रवृत्तिरेव न स्यात्. तस्मात् भगवत्प्रीत्यादिकमुद्दिश्य अथवा किञ्चित् अल्पोधिकारी स्यात् यदि, तर्हि मोक्षमात्रमुद्दिश्य यदि किञ्चित् कर्म क्रियेतापि, परन्तु स्वर्गमुद्दिश्य अथवा अल्पम् ऐहिकमेव वा किञ्चित् फलमुद्दिश्य यदि कर्म क्रियते तर्हि तत् बन्धकं भवति. अत एव तृतीयेऽध्याये यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः इत्युच्यते. तत्र यज्ञशब्दस्य अर्थः प्राज्ञः उक्तः अद्य पूर्वसत्रे. स एव अर्थः. विष्णोर्थात् अनुष्ठितात् कर्मणः अन्यत्र यदि कर्म अनुष्ठीयते तर्हि सः तत् कर्म बन्धकं भवति इत्यभिप्रायः भवति. तस्मात् वेदानाम् अर्थग्रहणविषये अत्यन्तम् अवहितैर्भाव्यम् अस्माभिः. इत्येवं रीत्या निष्कामकर्मानुष्ठानं यदा उच्यते तदा प्रश्नो भवति, इदं निष्कामकर्मानुष्ठानं कियत्पर्यन्तम् अनुसर्तव्यं भवति, उत्तरावधिः कश्चन आवश्यकः खलु इति. तदर्थमुच्यते सत्यं तत्र यावत्पर्यन्तम् अपरोक्षज्ञानं जायते तावत्पर्यन्तं तु तादृश अपरोक्षज्ञानोद्देशेनैव तत्प्राप्त्यर्थमेव इदं सर्वं निष्कामकर्मानुष्ठेयं भवति. यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च इत्यादिना तत् निरूप्यते. अयमेव अवकाशः इति जानन् अर्जुनः मध्ये किञ्चित् पृच्छति. किमिति? स्थितप्रज्ञस्य का भाषा समाधिस्थस्य केशव. केवलं स्थितप्रज्ञशब्दः श्रूयते अस्माभिः, तस्य अर्थः कः इत्युक्तौ तत्र अस्माकं सिद्धान्तरीत्या तु अर्थः एवमस्ति. स्थितप्रज्ञशब्दः अपरोक्षज्ञानी वचनः. स्थिता प्रज्ञा यस्य इति बहुव्रीहिमाश्रित्य अपरोक्षज्ञानी इत्यर्थः. स्थितप्रज्ञस्य का भाषा इत्यनेन स्थितप्रज्ञस्य लक्षणं पृच्छ्यते अर्जुनेन. अपरोक्षज्ञानिनः किं लक्षणम् इति. तत्र कृष्णः वदति, प्रागुक्तं खलु अपरोक्षज्ञानिनः लक्षणम्. अपरोक्षज्ञानी यः समाधिस्थो भवति सः इत्युक्तं खलु इति वदति, वदेत्, परन्तु तस्य अवकाशं न ददाति अर्जुनः. समाधिस्थस्य इति वदति. समाधिस्थत्वम् अपरोक्षज्ञानिलक्षणमिति मया अवगतं, त्वया पूर्वमुक्तं, परन्तु लक्षणान्तरं पृच्छ्यते इति अर्जुनस्य आशयः अस्ति. यतः समाधौ तिष्ठति यदा अपरोक्षज्ञानी तत्काले तल्लक्षणम् अस्माभिः कथञ्चित् ज्ञातुं शक्यं, परन्तु प्रतिदिनं प्रतिक्षणमपि समाधिस्थः कोऽपि अपरोक्षज्ञानी न भवति.
व्याख्यानादिकं कुर्वन् भवति, पूजादिकं कुर्वन् भवति, तदा तु समाधिस्थो न भवति। तस्मात् समाधिस्थत्वं यावल्लक्ष्यभावि न भवति, तत् कादाचित्कमेव भवति। तादृशं लक्षणं व्यवहारोपयोगि न भवति। तस्मात् व्यवहारोपयोगि किञ्चित् लक्षणं वदतु इति अर्जुनस्य अभिप्रायः अस्ति। तदर्थं कृष्णः प्रारभते। यद्यपि कृष्णः विस्तरेण अपरोक्षज्ञानि लक्षणं तस्य प्रवृत्त्यादिकं सर्वमपि सम्पादयति, निरूपयति, परन्तु तत्र अस्माकं प्रश्नः भवति, कर्मयोगनिरूपणार्थं प्रवृत्तः कृष्णः व्यर्थम् इमम् उद्यमं चकार, कुतः अपरोक्षज्ञानि लक्षणादिकं विस्तरेण प्रतिपादयामास, अर्जुनो वा कुतः पप्रच्छ इत्यादिकः प्रश्नः भवति। परन्तु अपरोक्षज्ञानिनां किं लक्षणमिति अस्माभिः यदा ज्ञायते तदा किञ्चिदिव तत्र उत्तरं लब्धुं शक्यते। तत्र इदमस्ति, प्रजहाति यदा कामान् सर्वान् पार्थ मनोगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते इति बहुभिः श्लोकैः तस्य निरूपणं कृतमस्ति अत्र गीतायामेव, परन्तु एक एव श्लोकः मया उपात्तः अस्ति। तत्र मनोगताः कामाः तस्य न भवन्ति, सः लौकिककामनावान् न भवति, तदपि स्वरसतः इति ज्ञेयं भवति। यतः अग्रे गत्वा कूर्मदृष्टान्तः उपात्तः अस्ति खलु, यदा संहरते चायं कूर्मोऽङ्गानीव सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता इति अग्रिमवचने दृष्टान्तानुसारेण इदम् उन्नेयं भवति। तस्य इदानीं यदि पुरतः किञ्चित् भक्ष्यमस्ति, बालकस्य तद् ग्रहणेच्छा भवति, शीघ्रं गत्वा तद् गृह्णाति, भक्षयति च। परन्तु किञ्चिदिव विवेकी यः पुरुषः जातः तस्य मनसि इच्छा जायते इदं भक्षणीयम् इति, परन्तु हस्तं न प्रसारयति, केवलं मनस्येव विभावयति। एवमेव यदि विवेकः अग्रे अभिवृद्धः भवति, शास्त्रस्य संस्कारः अपि यदा बुद्धेः जायते, अपरोक्षज्ञानी च यदा जातः, तदा किं भवति, तस्य तादृश इच्छैव न जायते। इदमेव हि इन्द्रियाणाम् अन्तर्गमनं नाम। ते यत्र सन्ति ते तत्रैव सन्ति इन्द्रियाणि, तानि इन्द्रियाणि तत्रैव सन्ति, परन्तु विषयं प्रति अनुधावनं यत् अथवा जीवस्य यदन्तः एवं अहं तिष्ठामि इति न भवत्येव इति या आशा औत्कट्यं वर्धते, सा न भवति अपरोक्षज्ञानिनी। भवतु तेन अस्माकं को लाभः, अपरोक्षज्ञानी एवं स्यात्, मार्गे अटनावसरे कश्चन एवम् अस्माकं लभ्येतापि, तेन वा किं प्रयोजनं स्यात् इत्युक्ते अपरोक्षज्ञानिनि यत् स्वरसतः अस्ति तत् अस्माभिः प्रयत्नेन सम्पाद्यमिति बोधनाय भगवता इदमुच्यते। इदं खलु निष्कामकर्मानुष्ठाने उपयोगी, अनन्तरञ्च अपरोक्षज्ञाने उपयोगी भवति। तस्मात् अपरोक्षज्ञानी यथा भवति सः किं करोति तत् सर्वमपि क्रमेण अस्माभिः द्रष्टव्यं। तत् तस्य स्वभावः इति दृश्यते, अस्माभिः प्रयत्नेन अस्मासु तत् सम्पाद्यम् इत्यत्र कृष्णस्य तात्पर्यमस्ति इति यदा विभावयामः तदा सर्वेषामपि श्लोकानां सार्थक्यं भवति इति एतावत् अत्र अहं निरूपयामि। अध्यायपरिसमाप्तिः अत्रैव सम्पद्यते। किमिति अपरोक्षज्ञानि स्वरूपनिरूपणे एव इदं सम्पद्यते। तत्र द्वितीयाध्यायस्य अन्तिमः श्लोकस्तु पूर्वसत्रे एव प्रसङ्गात् मया उद्धृतः व्याख्यातश्च। तस्मात् तृतीयाध्यायं प्रविशामि। तत्र तृतीयाध्याये तु अस्यैव विस्तरः अस्ति, कर्मयोगस्यैव विस्तरः अस्ति। कथमित्युक्ते तत्र अर्जुनः पृच्छति, जायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन, तत् किं कर्मणि घोरे मां नियोजयसि केशव इति। तत्र प्रश्नबीजं किं, कर्मानुष्ठानं तु कर्तव्यमिति प्रागेव उक्तं, परन्तु दूरेण ह्यवरं कर्म बुद्धियोगाद्धनञ्जय इति पूर्ववाक्यं यदस्ति तदेव प्रश्नबीजम् इति आचार्याः तात्पर्ये उल्लेखं कुर्वन्ति। तस्मात् घोरे कर्मणि इति युद्धे घोरत्वञ्च कुतः, इदानीं गृहस्थाश्रमधर्माः बहवः सन्ति, तत्र तु युद्धं तावत् घोरं कर्म भवति, यतः तत्र रागद्वेषादेः अवश्यं प्रवेशः भवति।
यदि अग्रे विद्यमानस्य विषये अस्माकं वैरित्वाद्यनुसन्धानं न स्यात् तर्हि प्रहाराय उद्यम एव न भवेत्। कुतः प्रहारः कर्तव्यः इति निवृत्तिः स्यात्, सः प्रहरति। तस्मात् घोरं युद्धं कर्तुं कुतः मां प्रवर्तयसि इति तस्य प्रश्नः अस्ति। तत्र व्यामिश्रमिव वाक्यं भगवतः, व्यामिश्रेणेव वाक्येन भगवतः वाक्यं व्यामिश्रमिव दृश्यते। भगवतः वाक्यं वस्तुतः व्यामिश्रं नास्ति। अत एव बुद्धि व्यामिश्रेणैव वाक्येन बुद्धिं मोहयसि इव मेति इव शब्दप्रयोगः अस्ति। परमात्मनः मोहने तात्पर्यमपि नास्ति, भगवान् नैव मोहयति, किञ्चित् स्पष्टीकरणाय अयं प्रश्नः भवति। अर्जुनस्य तु उद्देशः अस्ति सन्न्यासाश्रमस्वीकारेण क्वचित् वनवासादिकं सम्पाद्य तत्रैव भिक्षाटनादिना वा अथवा यथालब्धफलादिना वा जीवननिर्यापनं भवतु, अनेन युद्धेन किं गृहस्थाश्रमधर्मेण किम् इति। तत्र भगवता उच्यते तत्र अधिकारिणो द्विविधाः इति। किमिति ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनाम् इति। तत्र सत्रद्वयात् प्रागेव अद्वैतभाष्यरीत्या अयमर्थः निरूपितः आसीत्, परन्तु इदानीं मया निरूप्यते। अस्माकं सिद्धान्तरीत्या द्वैतसिद्धान्तरीत्या एवं भवति, तत्र केवलं कर्मानुष्ठातारः इति न सन्ति, केवलं ज्ञानसम्पादयितारः इति न सन्ति। ज्ञानं कर्म इति उभयोरपि मोक्षे उपयोगः अस्ति। तत्र पक्षिणः पक्षयोरिव उपयोगः इति नास्ति, परन्तु अस्ति, द्वयमपि उच्यते। इदं कथं विरुद्धं भवति खलु चेत् किञ्चिदस्ति, विविच्य यदि दृश्यते तदा ज्ञातुं शक्यते। अपरोक्षज्ञानात् प्राक् यत् कर्म अनुष्ठीयते तत् ज्ञाने उपयुज्यते। इदञ्च न अमूलं, यतः कृष्णः एव भगवद्गीतायाम् अग्रे चतुर्थेऽध्याये इति मन्ये सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते इति। यः अपरोक्षज्ञानम् एतावत्पर्यन्तं न सम्पादितवान् तस्य अनुष्ठितं सर्वमपि कर्म ज्ञाने परिसमाप्यते, नाम अपरोक्षज्ञानफलकं भवति। अपरोक्षज्ञानोत्तरमपि कर्म करोति, यतः अपरोक्षज्ञानिनमेव अर्जुनं प्रति खलु कृष्णः कर्म कुरु इति आदिशति। तस्मात् अपरोक्षज्ञानिनापि कर्म कर्तव्यं। तत् कुत्र उपयुज्यते इत्युक्तौ मोक्षे आनन्दातिशयार्थम् उपयुज्यते। मोक्षे आनन्दातिशयो नाम तस्य निरूपणं किञ्चित् अधिकं भवति, तदिदानीं न स्पृशामि। आनन्दातिशयार्थम् इत्येव शब्दं स्थापयामि, तत्र अत्यन्तं स्पष्टं निरूपणम् अधिकं भवति, तदिदानीं मास्तु। एवं रीत्या तत्र अपरोक्षज्ञानोत्तरं कर्म इति यदि स्वीक्रियते तर्हि पक्षिणः पक्षौ इव ज्ञानकर्मयोः समुच्चयः। अपरोक्षज्ञानात् प्राक् इति यदि स्वीक्रियते तदा तु तस्य न सहयोगः इति, ज्ञानकर्मसमुच्चयः असमुच्चयश्चेति उभावपि उपपद्येते इति विभावनीयम्। इदं संक्षेपतः, तत्र विस्तरेण बहु अस्ति, तदिदानीं मास्तु। तर्हि साङ्ख्ययोगानुष्ठातारः कर्मयोगानुष्ठातारः इत्यत्र तर्हि कर्म ज्ञानयोः उभयोरपि उभयत्र प्रवेशे विभाग एव न स्यात् इत्युक्तौ प्राचुर्याभ्यां व्यवस्था। तत्र दृष्टान्तः उच्यते चेत् तत्र क्षीरनीरयोः मिश्रणस्थले अल्पीयः पयः भवति, नीरं तु अधिकं। तत्र तद्विषये किमित्युच्यते, कश्चन अधिकजलप्रवेशेन क्षीरं विक्रेतुम् आगच्छति, नीरं दीयते भोः त्वया इत्युच्यते। तत्र क्षीरस्य अंशः अल्पीयान् अस्ति इति खलु अस्माकम् आशयः। तद्वदेव अत्रापि ज्ञानयोगः इत्युक्तौ ज्ञानप्रचुरो योगः इत्यभिप्रायः। कर्मयोग इत्युक्तौ कर्मप्रचुरो योगः इत्यर्थः। तत्रापि पुनः के अधिकारिणः कियान् अंशः तेषां साधनभागे कर्म अस्ति अथवा कियान् भागः ज्ञानस्य अस्ति इत्यादिकं बहु विस्तरेण अस्ति, तदिदानीं न निरूप्यते समयाभावात्। तत्र तु तादृशविभागविषये अर्जुनस्य प्रश्नः अस्ति, अस्माभिस्तु मोक्षः प्राप्यः, मोक्षस्तु नैष्कर्म्यपदवाच्यः। नैष्कर्म्यपदस्य यदा विभज्य वयं पश्यामः तस्य अर्थं तदा निष्कर्म प्राप्य भूतः मोक्षः इति।
निष्कर्मत्वं नाम कर्माभावः कर्म अननुष्ठानेन मोक्षः प्राप्यते त्वया तु कर्म अनुष्ठेयमिति विपरीततया उच्यते खलु कथमिदं सङ्गच्छते इति प्रश्नः तत्र तु भगवान् वदति न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते नैष्कर्म्य शब्दस्तावदस्ति परन्तु त्वयोक्तरीत्या अर्थः वर्णनीयः इति कथं भवति कर्मणाम् अननुष्ठानम् इदानीं कर्मणाम् अननुष्ठानं तेन च मोक्षः इति कुतस्त्वया उच्यते मोक्षप्राप्त्यर्थम् इति परन्तु अन्तः अभिप्रायः अस्ति युद्धस्य परिहारः कर्म सामान्यस्य परित्यागे युद्धस्यापि परिहारः भवति इति तव आशयः अस्ति परन्तु कर्म सामान्याभावः इति यदा त्वया उच्यते तदा कर्म सामान्याभावस्त्वया सम्पादयितुं शक्यते वा अत एव अग्रिमः श्लोकः न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत् यत्किञ्चित् कर्म कर्तव्यमेव देह संरक्षणार्थमपि वा कर्म कर्तव्यं चेत् तर्हि कर्माभावपदस्थले कर्मशब्दस्य सङ्कोचः करणीयः सङ्कोचः करणीयश्चेत् तत्र विहितकर्म विहाय अथवा विहितकर्माणि विहाय अन्येषां कर्मणाम् अकरणं यदा भवति तदा ज्ञानं सम्पाद्य मुक्तो भवति इति नैष्कर्म्यशब्दार्थः व्याख्यातुं शक्यते तत्र तु सकामकर्मणा मोक्षः न प्राप्यते इत्यत्र मुख्यं तात्पर्यमस्ति नैष्कर्म्यशब्दस्य एवं रीत्या यदा व्याख्यानं क्रियते तर्हि कोऽपि न विरोधः अस्ति मोक्षस्य नैष्कर्म्यशब्दवाच्यत्वं न हीयते इति भगवान् व्यवस्थापयति तस्मात् कर्म करणीयमेव तच्च निष्कामं करणीयं कामराहित्येन करणीयं तत्र प्रधानतः कर्मकरणम् इत्युक्ते सर्वेषामपि कर्मणां कथञ्चित् यज्ञरूपत्वं तत्रापि विशेषतः कर्मयोग अधिकारी अर्जुनः इति कृत्वा कर्मयोगं तस्मै उपदिशति यद्यपि यावत् कर्म अनुतिष्ठति अर्जुनः ततोप्यधिकं ज्ञानं तस्य अस्ति देवत्वात् देवाः तथाविधाः भवन्ति परन्तु ते कर्मयोगिनः इत्युच्यन्ते यतः अन्यापेक्षया अधिकं कर्म कुर्वन्ति परन्तु तेषां तैः यत् कर्म क्रियते ततोप्यधिकं ज्ञानम् अस्ति परन्तु ते कर्मयोगिनः इति व्यपदेशवन्तः भवन्ति कुतः इतरापेक्षया अधिककर्मवन्तः इत्येतावद्रीत्या मनुष्याः वा गन्धर्वाः वा यावत् कर्म कुर्वन्ति भगवत्प्रीतिकरं ततोपि अधिकतरं कर्म कुर्वन्ति ते स्वसामर्थ्यविशेषात् तत्र एवमस्ति कर्मकरणम् इत्युक्ते यज्ञस्य यदा आवश्यकता अस्ति यज्ञविषये जगच्चक्रप्रवर्तकत्वं यदि गृहस्थकर्मणा सः निवृत्तः स्व अधिकारविषयीभूतेन कर्मणा निवृत्तः तर्हि जगच्चक्रविघातकत्वम् आयाति जगच्चक्रविघातकत्वं कुतः इत्युक्तौ जगच्चक्रं निरूप्यते तत्र किमिति अन्नात् भवन्ति भूतानि पर्जन्याद् अन्नसम्भवः यज्ञात् भवति पर्जन्यः यज्ञः कर्मसमुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षर समुद्भवं तस्मात् सर्वगतं ब्रह्मा नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रम् इति श्लोकद्वयेन जगच्चक्रं निरूपितमस्ति तत्र चक्रम् इत्युक्ते एकत्र आरभ्य पुनस्तत्रैव आगन्तव्यं भवति तदा तु चक्रम् इति निरूपयितुं शक्यते तदिदानीं कथं भूतानि आरभ्य भूतपर्यन्तम् आयातं तस्मात् चक्रत्वं सम्पादयितुं शक्यते भूतान्यारभ्य भूतपर्यन्तम् इति कथं यदि पृष्ठतः गच्छामः इदानीम् अन्नात् भवन्ति भूतानि अन्नात् रेतोद्वारा भूतानाम् उद्भवः भवति इति भूतानि सम्पाद्य ततः पश्चात् अन्नस्थितिः अन्न उत्पत्तिश्च पर्जन्यात् भवति पर्जन्यात् अन्नसम्भवः पर्जन्य शब्देन मेघस्य वा आदित्यस्य वा इति तत्र अर्थभेदः तत्र भाष्ये वर्णितः अस्ति पर्जन्यशब्दमेव स्थापयामि पर्जन्याद् अन्नसम्भवः तत्र पर्जन्यस्य कथम् उत्पत्तिः पर्जन्यः देवताविशेषः तस्य उत्पत्तिः कथम् इत्युक्ते ततः पश्चात् यज्ञस्य स्थितिः यज्ञात् पर्जन्यः पर्जन्याद् अन्नम् अन्नात् भूतानि इति अग्रे पृष्ठतः यदि आगच्छामः तत्र यज्ञात् पर्जन्यः कथं जायते इत्युक्तौ यज्ञशब्देन खलु तत्र दीयमाना आहुतिः स्वीक्रियते आहुतिपुष्टत्वं तस्य शरीरस्य भवति इति कृत्वा विशिष्टाकारेण यज्ञजन्यत्वं पर्जन्यस्य इत्युच्यते अनन्तरं यज्ञः कर्मसमुद्भवः इति तत्र आहुत्यादिकं कदा दातुं शक्यते यदि काचन क्रिया पुरुषेण जायते तदा तु यज्ञः सम्पद्यते
तच्च कर्म कथं जायते कर्म ब्रह्मोद्भवं विद्धि ब्रह्मशब्देन तु अत्र मतान्तरात् वैलक्षण्यमस्ति ब्रह्मशब्देन परब्रह्मैव स्वीक्रियते परब्रह्म जन्यं कर्म कथम् इत्युक्ते स एव खलु स्वतन्त्रः कर्ता तदिदानीं प्रागपि निरूपितम् अग्रेपि निरूप्यते ब्रह्माक्षरसमुद्भवम् अक्षरशब्देन इदानीं वेदरूपवर्णाः स्वीक्रियन्ते वेदव्यङ्ग्यत्वं भगवतः अस्ति तादृश अक्षराणि च अक्षरात्मको वेदः भूतैः उच्चार्यते यदा वयं सम्यक् उच्चार्य वेदमुच्चार्य वेदाभिव्यक्तिं सम्पाद्य तस्य अर्थावधारणं सम्पादयामः तदा प्रसन्नेन भगवता सम्यक् कर्म कार्यते तादृशकर्मणा च आहुतिः पर्जन्यम् उपतिष्ठति पर्जन्यश्च तेन पुष्टः वृष्ट्यादिकं करोति तेन च अन्नं जायते अन्नात् भूतानि एवं चक्रभूतेन भूतपर्यन्तं चक्रसम्पादनं सञ्जातम् एवं रीत्या तत्र प्रधानः अंशः कः इत्युक्तौ अत्र परं ब्रह्मैव यतः परं ब्रह्म यदि अस्माभिः कर्म न कारयेत् तर्हि इदं जगच्चक्रमेव न स्यात् तस्मात् जगच्चक्रं भगवान् स्वयं प्रवर्तयति तत्र वयम् अस्माकं तस्य अनुचराः भूत्वा सेवां कुर्मः एवं यदि प्रवर्तितं चक्रम् अस्मद्रीत्या यदि वयं न प्रवर्तयामः तर्हि अघायुरिन्द्रियारामः मोहं पार्थ स जीवति तत्र एवं भवति इदं सर्वं यज्ञानुष्ठानकर्तुः गृहस्थस्य स्यात् यतेः कथम् इत्यादिकः प्रश्नः भवति तत्र उच्यते तस्यापि दानादिकमस्ति तस्यापि जलेन तर्पणादिकमस्ति प्रदक्षिणादिकमस्ति विद्यादानमस्ति स्वभिक्षापात्रस्थित अन्नदानादिकमप्यस्ति इत्यादिकया रीत्या तस्यापि यज्ञः कश्चन अस्ति इति निरूप्यते एवं कर्मानुष्ठानस्य आवश्यकत्वं निरूप्य एतादृशकर्मानुष्ठानरूपं युद्धं कुरु इति सम्पाद्य अपरोपि हेतुः उच्यते लोकसंग्रहमेवापि सम्पश्यन् कर्तुमर्हसि लोकसंग्रहमेव इति एव शब्देन अन्यः हेतुः न निराक्रियते यतः अपि शब्दः अग्रे अस्ति लोकसंग्रहमेवापि इदमेव वा पश्यन् कुरु अन्यत् प्रयोजनं ते मनसि स्यात् मा वा इदमेव वा प्रयोजनं पश्य यतः लोकसंग्रहरूपमेव प्रयोजनम् अनुसन्धाय अहमपि कर्मणि प्रवर्ते इति भगवान् उपदिशति तत्र लोकसंग्रहशब्दार्थः तत्र अद्वैतविशिष्टाद्वैतयोर्निरूपितः अस्माकमपि लोकसंग्रहशब्दार्थः अस्ति लोकस्य संग्रहः नाम स्वकर्मणि प्रवर्तनं यतः संग्रहशब्दस्य स्वारस्यमपि तथैव अस्ति सम्यक् ग्रहणं इदानीम् अपरोक्षज्ञानिनिष्ठतया यदा उच्यते अपरोक्षज्ञानी सत्कर्म मार्गे गच्छति स्वेन सह सम्यक् अन्यमपि लोकं गृहीत्वा गच्छति इति लोकसंग्रहः इति शब्दार्थस्वारस्यमस्ति यदि भगवान् लोकसंग्रहं करोति तदपि अग्रे उच्यते खलु भगवान् लोकसंग्रहं करोति इत्यत्र कुतः कथम् इत्युक्ते भगवानपि यथा पशून् कश्चन पालः स्वेन सह गृहीत्वा गच्छति तद्वत् सर्वानपि जनान् स्वयमेवं गच्छन्त स्वस्य पुरतः पृष्ठतो वा जनान् नयति इति तस्यापि लोकसम्यग्रहः इति लोकसंग्रहशब्दार्थः लोकस्य स्वकर्मणि प्रवर्तनम् इत्येवं रूपः अर्थः लोकसंग्रहशब्दार्थः अत्र निरूपितः अस्ति एवं रीत्या कर्मणि प्रवृत्ताः जनाः सन्ति तेषां समर्पणं तदपि उच्यते मयि सर्वाणि कर्माणि इति निमेषद्वये समापयामि मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशीर्निर्ममो भूत्वा युद्धस्य विगतज्वरः इति तत्र अध्यात्मचेतसा इत्यस्य कोऽर्थः अध्यात्मचेतसा इत्यस्यापि अस्माकम् अर्थभेदः अस्ति अधिकश्चासौ आत्मा च अध्यात्मा इति शब्देन परमात्मा गृह्यते तस्मिन् यत् चेतः तेन चेतसा युक्तः कर्मत्वं कुरु इति तस्मिन् चेतः नाम किम् इत्युक्ते सः स्वतन्त्रः कर्ता इति प्रसिद्धः अस्माकं श्लोकः अस्ति अत्रैव तात्पर्ये उल्लिखितः सः नाहं कर्ता हरिः कर्ता तत्पूजा कर्म चाखिलं तथापि मत्कृता पूजा त्वत्प्रसादेन नान्यथा तद्भक्तिस्तत्फलं मह्यं तत्प्रसादः पुनः पुनः कर्मन्यासः हरावेवं विष्णोस्तुष्टिकरः सदा इति स्फुटार्थश्लोकः तस्य विवरणं पुनः न क्रियते एवं रीत्या अनुसन्धानं सदैव स्यात् श्लोकपठनमेव मा भूत् तस्य अर्थानुसन्धानं स्यात् तदा तु अध्यात्मचेतसा इति भवति
कर्माणि सन्न्यस्य एवं रीत्या तत्र कर्मणां सन्न्यासः नाम काम्यकर्मसन्न्यासः इत्येव कामत्यागः एव क्रियते तत्र एवं रीत्या यदा कर्मानुष्ठानं क्रियते तदैव तस्य फलसम्पादकत्वम् अस्ति ये तु एवं नानुतिष्ठन्ति तत्र असूय एव कारणं यथा दुर्योधनादयः एवं न कुर्वन्ति युद्धमेव कुर्वन्ति ते परन्तु एवं न कुर्वन्ति तस्मात् तेषां दोषः भवति एवं रीत्या कर्मानुष्ठाने कथं हेतुहेतुमद्भावः इत्युक्ते अत्यन्तं प्रमुखः अपरः अपि श्लोकः अस्ति प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः अत्र अर्थत्रयं वर्णितम् आचार्यैः प्रकृतेः गुणैः इत्यस्यैव अर्थत्रयं प्रकृतिशब्देन प्रकृष्टकृतिमान् भगवान् गृह्यते प्रकृतिशब्देन मूलजडप्रकृतिर्गृह्यते प्रकृतिशब्देन जीवस्वभावः गृह्यते एवं रीत्या तत्र प्रधानः चेतनः प्रवर्तकः स्वतन्त्रो भगवान् अस्वतन्त्रः कर्ता जीवः तस्य स्वभावः एवं तत्र सहकारिणी मूलजडप्रकृति तस्य विकारभूतानि इन्द्रियाणि इत्यादिकम् एतैः कर्म क्रियते इत्येतत् यः न जानाति तस्य अयं दोषः भवति अहमेव कर्ता इति मूढात्मा मन्यते सः दोषेण लिप्यते एतत् सर्वं श्रुतवतः अर्जुनस्य मनसि अन्ते एकः प्रश्नः आगतः अस्ति तत्र कुतः प्रश्नस्य आगतिः इति सङ्गतिनिरूपणार्थं पुनः क्लेशः भवति साक्षादेव प्रश्नं स्वीकरोमि अथ केन प्रयुक्तोऽयं पापं चरति पूरुषः अनिच्छन्नपि अत्रैव सङ्गतिः स्फुटा अस्ति कस्य पापं कर्तुम् इच्छा अस्ति तथापि पापं करोति कुतः इत्युक्तौ कामः अत्र कारणम् इति काम एष क्रोध एषः अत्रापि अस्माकम् अर्थविशेषः अस्ति काम एष क्रोध एषः इति पदार्थद्वयस्य उल्लेखः नास्ति कामस्यैव क्रोधशब्देन पुनरपि उल्लेखः भवति काम एव क्रोधः कथं भवति कामस्यैव विकारः भूतः क्रोधः इति वा तथापि नास्माकं मतमस्ति तद् अन्यद् मतं परन्तु अस्माकं मतमस्ति कामजन्यवृत्त्यन्तरं क्रोधः इति तर्हि काम एष क्रोधः इति चेत् तत्र कार्यकारणयोरभेदोपचारात् तत्र वेदेषु बहुशः तादृशाः प्रयोगाः दृश्यन्ते गोभिश्रीणीतमत्सरम् इति तद्वत् अयं प्रयोगः एवञ्च काम एषः क्रोध एषः रजोगुणसमुद्भवः तस्मात् क्रोधकारणीभूतत्वात् काम एव महान् शत्रुः तस्य संहारः त्वया कर्तव्यः कामः आवृणोति कथम् आवृणोति इत्युक्तौ दृष्टान्तत्रयं प्रदर्शितं भगवता धूमेन आव्रियते वह्निः इति एकः यथा आदर्शः मलेन इति द्वितीयः दृष्टान्तः उल्बेन आवृतो गर्भः इति तत्र दृष्टान्तत्रयस्य वैयर्थ्यम् इति शङ्का तत्र उत्तम मध्यम अधम अधिकारीणां कर्मण कामेन यथा आवरणं क्रियते इत्यत्र दृष्टान्तार्थं दृष्टान्तत्रयम् इति संक्षेपतः उच्यते तस्य विवरणं न क्रियते मया एवं रीत्या सर्वस्याप्यधिकारिणः कामेन आवरणमस्ति तस्मात् कामहननं सर्वैरपि कर्तव्यमेव कथं शत्रुहननं कर्तव्यं चेत् शत्रुः कुत्र अस्ति इति ज्ञेयं खलु तस्य अधिष्ठानं किम् इति प्रश्नः भवति तदा इन्द्रियाणि मनः बुद्धिः तस्य अधिष्ठानम् उच्यते अत्रैव कामः अस्ति तर्हि कथं तस्य हननं कर्तव्यं बाणेन वा खड्गेन वा गदया वा इति प्रश्नः भवति एतादृश आयुधैः सः न हन्यते किन्तु कथं ज्ञानरूपशस्त्रेण हन्यते ज्ञानञ्च कीदृशम् इत्युक्तौ तारतम्यज्ञानं तत्र इन्द्रिय मनोबुद्ध्यादिरूपतत्त्वानि यानि प्रसिद्धानि सन्ति तेषाम् अभिमानिनः देवाः सन्ति तेषां देवानां तारतम्यं विज्ञाय तेषां सर्वेषामपि नियन्ता भगवान् इति यदा ज्ञायते तादृश भगवदनुग्रहेणैव कामस्य हननं सम्पादयितुं शक्यते नान्यथा एवं बुद्धेः परं बुद्ध्वा संस्तभ्यात्मानमात्मना जहि शत्रुं महाबाहो कामरूपं दुरासदम् इति बाह्यशत्रुहननं तु किञ्चिदेव कामरूपशत्रुहननं तु प्रबलमस्ति तदवश्यं सर्वैः सम्पाद्यमिति भगवतः आदेशः अस्ति अत्र तृतीयाध्यायः समाप्नोति इमम् अवकाशं दत्तवद्भ्यः अत्र विद्यालये अधिकृतेभ्यः प्रांशुपालेभ्यः तथा आचार्याः मणिशास्त्रिणः सन्ति तेभ्यश्च अहं कार्तज्ञं निवेदयामि सर्वांश्च श्रोतॄन् अभिनन्द्य इमं ज्ञानसेवारूपं भगवतः
पादयोः समर्प्य विरमामि. श्रीकृष्णार्पणमस्तु. ஸ்ரீ குருभ्यो நமः. இன்னைக்கு பகவத்கீதா மதத்ரய விவேச்சனம்ங்கிற இந்த காரியசாலை முதல் நாள் ரொம்ப நன்னா நடந்தது. அத்வைத்தம், விசிஷ்டாத்வைத்தம், துவைத்தம் அப்படிங்கிற 3 விஷயத்துலையுமே வக்தாக்கள் ரொம்ப நன்னா சொன்னாங்க. அதில் சந்தேகமே இல்லை. விசேஷமாக நமக்கு துவைத்த மதத்தில் சொல்கிறவா அவள் ரொம்ப பிரயத்தனம் பண்ணிட்டு வந்திருக்கான்னு தெரியுது. நிறைய சொல்லி சொல்லி பழக்கம் வேறு இருக்குதுன்னு தெரிகிறது. அதில் நிறைய கிருஷி பண்ணியிருக்கா. ஏன்னா அதுலேருந்து முக்கியமான விஷயங்கள்லாம் எடுத்து ரொம்ப அழகாக சொன்னால் எனக்கு ரொம்ப சந்தோஷமாக இருந்தது. விசிஷ்டாத்வைத்தத்தில் சொன்னவாலும் ரொம்ப நல்லா சொன்னால் மனசுக்கு ரொம்ப திருப்தியாக இருந்தது. அத்வைத்தம் எப்பவும் போல இருக்குது. ஆக இந்த மாதிரி ஒரு காரியசாலை பண்ணுறது நிஜமாகவே சஃலமாச்சு அப்படிங்கிறத நான் தெரிவிச்சுக்கிறேன். எனக்கு அதனால் நிறைய உபயோகமாச்சு. எனக்கு பிடிச்ச விஷயங்கள்லாம் நான் நோட்ஸ் மாதிரி எடுத்து வச்சுட்டேன். வேறு எப்போ வேணுமோ அனுசந்தானம் பண்ணிக்கலாம் அப்படின்னு. நமஸ்காரம். கௌரவ சமர்ப்பணம். அவளை கொஞ்சம் கௌரவிச்சுடுறோம். ஒரே நிமிஷம். अस्माकम् आह्वानम् अंगीकृत्य आगतवद्भ्यः कार्तिक महाशयेभ्यः कलाशालापक्षतः कार्यशालापक्षतश्च सम्माननं क्रियते. एवं भगवदीय आराधनमपि अद्य किञ्चित् परित्यज्य अस्माकं प्रार्थनाम् अंगीकृत्य आगतवद्भ्यः देहरीशस्वामिभ्यः कलाशालापक्षतः सम्माननं क्रियते. एवं दिनद्वयम् अत्रैव स्थित्वा ह्यः अपि अत्र अस्माकं कार्यशालार्थं किञ्चित् अत्र निवासं कृत्वा अत्र स्थितवद्भ्यः वासुदेव महोदयेभ्यः कलाशालापक्षतः कार्यशालापक्षतश्च सम्माननं क्रियते. सर्वेभ्यः वक्तृभ्यः कलाशालापक्षतः एवं अस्याः कार्यशालायाः पक्षतश्च पुनः पुनः धन्यवादान् समर्पयामि. सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परा. 39 श्लोकैः सन्न्यासयोगम् उपदिशति भगवान् श्रीकृष्णः अस्मिन् 5माध्याये.